नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। कारिका 50 अभवत्। एक हाँ 56 षट्पञ्चाशत्तम कारिका समाप्ता। तत्र वयम् अस्माकं विषयः आसीत् 56 57 ज्ञातः शब्दः एव बोधकः भवति। अज्ञातशब्देषु बोधकत्वं नास्ति तस्य निषेधः इति विषयः। तत्र 56 अहं विषयम् उपस्थापितवान्। तत्र मया प्रतिपादितम् एवमस्ति। तत्र विषयत्वमनापन्नैः शब्दैः न अर्थः प्रकाश्यते, न सत्तयैव ते अर्थानाम् अगृहीताः प्रकाशकाः इति अहम् उक्तवान्। शब्दस्य तदा अर्थस्य च सम्बन्धः पूर्वमेव गृहीतः भवति। यदि शब्दार्थयोः सम्बन्धः यस्य शब्दार्थयोः ग्रहणं सम्बन्धग्रहणं यस्य नास्ति, पूर्वं न जानाति, तर्हि तस्य तु केवल शब्दश्रवणेन केवलं तेषां सान्निध्येन सत्तया एव, केवल सत्तया शब्दस्य सत्तया किं न भवति, सः तेन प्रकाशकाः भवन्ति। ते अर्थप्रकाशकाः, अर्थबोधकाः। केवल शब्दाः अर्थबोधकाः न भवन्ति। अर्थग्रहणं शब्द अर्थयोः ग्रहणं सम्बन्धं यः जानाति तस्यैव सः शब्दः अर्थं बोधयति। यस्य शब्दार्थयोः सम्बन्धः नास्ति, ग्रहणं नास्ति, तस्य ग्रहणं न भवति, बोधकत्वं न भवति इति तस्यां कारिकायां वयं प्रतिपाद्य पुनः अगृहीतस्य शब्दस्य बोधकत्वे बाधकमाः इति अग्रिममस्ति। तत्र किमस्ति, 57 अगृहीतस्य शब्दस्य बोधकत्वे बाधकमाः इति उक्तम्। अर्थात् शब्दार्थसम्बन्धस्य ग्रहणं यस्य नास्ति, तत्र शब्दार्थसम्बन्धं यस्य नास्ति तस्य शब्दः अर्थबोधकः न भवति। केवलं सत्तया एव न भवति तत् कार्यम् इति तस्मिन् विषये पुनरपि तत्र किञ्चित् विवरणम् इतोपि एक श्लोकेन तं विवरणम् अग्रे नयति। कारिकां पठामः। विषयः स एव किञ्चित् भिन्नप्रकारेण तत्र प्रतिपादयति। अतो निर्ज्ञातरूपत्वात्
किमाहेत्यभिधीयते किमाहेत्यभिधीयते नेन्द्रियाणां प्रकाश्येऽर्थे नेन्द्रियाणां प्रकाश्यर्थे स्वरूपं गृह्यते तथा स्वरूपं गृह्यते गृह्यते तथा। तथा। एकनिमेष तुम एक काम करो पुनरपि एकवारम् अतो निर्ज्ञातरूपत्वात् अतो निर्ज्ञातरूपत्वात् किमाहेत्यभिधीयते किमाहेत्यभिधीयते नेन्द्रियाणां प्रकाश्येऽर्थे नेन्द्रियाणां प्रकाश्येऽर्थे स्वरूपं गृह्यते तथा स्वरूपं गृह्यते तथा। तत्र पदच्छेदं पश्यामः। अतः अनिर्ज्ञातरूपत्वात् किम् आह इति अभिधीयते न इन्द्रियाणां प्रकाश्ये अर्थे स्वरूपं गृह्यते तथा इति अस्ति। अतः अनिर्ज्ञातरूपत्वात् किम् आह इति अभिधीयते न इन्द्रियाणां प्रकाश्ये अर्थे स्वरूपं गृह्यते तथा। तत्र किमस्ति इदानीम् एकैकं शब्दं पश्यामः। अतः अतः इति आरम्भः। अतः इत्युक्ते गृहीतस्यैव शब्दस्य बोधकत्वात् इत्यर्थः। शब्दार्थसम्बन्धः अथवा शब्दार्थसम्बन्धः यः गृहीतवान्, शब्दार्थसम्बन्धं यः गृहीतवान् तस्यैव अर्थबोधः भवेत् इति। तदेव गृहीतस्यैव शब्दस्य बोधकत्वात्, यस्य शब्दस्य ग्रहणमस्ति अर्थेन सह तस्यैव शब्दस्य बोधकत्वं भवति। तदेव अतः इत्युक्ते। अतः इत्युक्ते गृहीतस्यैव शब्दस्य बोधकत्वात् यदा शब्दस्वरूपम् अनिर्ज्ञातं भवति। अनिर्ज्ञातम् अनिर्ज्ञातम् इत्युक्ते न निर्ज्ञातम्। अनिर्ज्ञातं निर्ज्ञातम् इत्युक्ते निर्धारितम् इत्यर्थः। निर्धारितं रूपं तदेव निर्ज्ञातरूपं। न निर्ज्ञातरूपम् अथवा न निर्धारितं रूपं यस्य तद् अनिर्धारितम् अथवा अनिर्ज्ञातम्। तर्हि अनिर्ज्ञातरूपत्वात् इत्युक्ते शब्दार्थसम्बन्धग्रहणं यस्य नास्ति इति। अर्थात् अर्थजोतजनक शब्दस्वरूपं प्रत्यय अभावात्, अर्थप्रत्यय अभावेन अर्थबोधजनक शब्दस्वरूप निर्धारणाय किमाह इति अभिधीयते इति। तत्र एकं वयं किमपि वदामः, सः तत् शृणोति, परन्तु तस्य शब्दस्य तस्य अर्थेन सह यः सम्बन्धः अस्ति तस्य ग्रहणं तस्य नास्ति। अतः शब्द अर्थयोः ग्रहणं तस्य नास्ति। तर्हि सः किम् उक्तम् इति ज्ञातुं तस्य अर्थग्रहणाय सः किं पृच्छति? हे भवान् किम् उक्तवान् इति पृच्छति। किमाह इति पृच्छति। तदेव अतः अनिर्ज्ञातरूपत्वात् अर्थात् शब्दार्थसम्बन्ध अग्रहणेन किं भवति? शब्दे श्रुते अपि तदस्माभिः अध्याहार्यं, तद् तत्र नास्ति। तत्र ब्राकेट् मध्ये शब्दे अध्याहार्ये अपि, शब्दे श्रुते अपि, शब्दे श्रुते अपि
किं भवति सः अवगन्तुं न शक्नोति सः अवगन्तुं न शक्नोति इति कृत्वा किं भवति सः वदति यदा किमाह इति पृच्छति सः हे भवान् किम् उक्तवान् इति पृच्छति तस्य कारणं किमस्ति तस्य कारणम् एतदस्ति सः शब्दं श्रुतवान् परन्तु तस्य अर्थग्रहणं तस्य नास्ति अर्थात् शब्दार्थसम्बन्धग्रहणं नास्ति पूर्वधारणा नास्ति चेत् एवमेव वदति भवान् किम् उक्तवान् इति पृच्छति तदेव उक्तम् अतः अनिर्ज्ञातरूपत्वात् शब्दे श्रुते अपि किम् आह इत्यभिधीयते किम् आह इत्यभिधीयते इत्युक्ते किम् आह इति वारं वारं तत्र पृच्छति अभिधीयते पृच्छति इत्यर्थः पृच्छते सः तर्हि तत्र वदति प्रकाश्ये अर्थे तथा इन्द्रियाणां स्वरूपं न गृह्यते इति तत्र प्रकाश्ये अर्थे अर्थात् यः अर्थः बोधनीयः अस्ति तस्मिन् विषये इति प्रकाश्ये अर्थे यस्य अर्थस्य प्रकाशनम् अपेक्षितम् अस्ति तस्मिन् विषये इति अर्थः प्रकाश्ये अर्थे इत्युक्ते प्रकाश्ये अर्थे शब्दः किं करोति अर्थं प्रकाशयति तर्हि यस्मिन् प्रकाशे अर्थे इन्द्रियाणां स्वरूपं न गृह्यते इन्द्रियैः इन्द्रियाणां तत्र स्वरूपग्रहणं न भवति इन्द्रियाणि किं कर्तुं शक्यते यदा श्रवणेन्द्रिये कोऽपि शब्दः पतितः सत्वरं तस्य अर्थबोधः न भवति इन्द्रियाणां तत्र किमपि कार्यं नास्ति इन्द्रियाणि किं करोति केवलं श्रवणं करोति श्रवणेन कार्यं न भवति श्रुत्वा तस्य शब्दस्य अर्थावबोधः पूर्वमेव अस्ति चेत् तस्य अवगमनं भवति यदि अर्थावबोधः पूर्वमेव नास्ति तस्य शब्दस्य श्रवणेन केवल इन्द्रियाणां तत्र स्वरूपम् इन्द्रियाणां स्वरूपं न गृह्यते तत्र इन्द्रियाणां स्वरूपस्य तत्र ग्रहणं न भवति इत्यर्थः अर्थात् यदा श्रवणेन्द्रियेण शब्दस्य ग्रहणं भवति बुद्ध्या अर्थग्रहणं भवति एवमस्ति खलु शब्दश्रवणं केन इन्द्रियेण श्रोत्रेण बुद्ध्या अर्थग्रहणं भवति बुद्धौ अर्थग्रहणं भवति शब्दः स्वरूपेण ग्राह्यमस्ति तदनन्तरं सः तस्य अर्थं बोधयति तेन कारणेन तत्र ग्राहकः अपि अस्ति तर्हि एतस्य इदानीं तस्मिन् विषये पुनः अग्रे प्रतिपादयति परन्तु वयम् इन्द्रियाणां प्रकाश्यार्थे स्वरूपं न गृह्यते इत्यस्य केवलं तस्य विषयस्य किञ्चित् इतोपि व्याख्यानं करोमि अहम् तो मैंने हम किम् उक्तवान् इन्द्रिय श्रवणेन्द्रियः शब्दं गृह्णाति बुद्धौ अर्थग्रहणं भवति शब्दः स्वरूपेण ग्राह्यमस्ति तद्वयं ह्यः अपि चर्चां कृतवन्तः ग्राह्यत्वं ग्राहकत्वं च इति तद्वयं पूर्वमेव तत्र यदा प्रकाशस्य विषये तत्र उक्तं ग्राह्यत्वं ग्राहकत्वं च द्वे शक्ति तेजसो यथा तथैव सर्वशब्दानाम् एते पृथगिव स्थितः इति तत्र शब्दस्य स्वरूपं नाम ग्राह्यं तदनन्तरं तत्र अर्थबोधकत्वम् अस्ति इति कारणेन तद् ग्राहकं च भवति अर्थात् शब्दः स्वयं ग्राह्यमपि अस्ति तेन सह ग्राहकमपि अस्ति तत् कल्पितभेदः इति उपाधिभेदः इति वयं पूर्वं ह्यस्तनचर्चायां वयं दृष्टवन्तः एवमेवम् इन्द्रियाणि अपि तादृशानि एव भवन्ति इन्द्रियाणि अपि एवमेव भवन्ति इन्द्रियाणि अपि ग्राहकमपि भवति तस्य रूपस्य ग्राह्यमपि भवति इति भवति वा इति प्रश्नः यदा यदा शब्दः ग्राह्यमपि भवति ग्राहकमपि भवति
एवमेवम् इन्द्रियाणि ग्राहकम् अनन्तरं ग्राह्यं च किमर्थं न भवति इति प्रश्नः। यदा यदा शब्दस्य एवं स्वभावः अस्ति खलु, सः ग्राह्यमपि भवति ग्राहकमपि भवति, तर्हि इन्द्रियद्वारा ग्राह्यं भवति, तर्हि इन्द्रियाणि किमर्थं ग्राह्यम् अनन्तरं ग्राहकम्? इन्द्रियाणि ग्राहकाणि न भवन्ति, इन्द्रियाणि ग्राहकाणि न भवन्ति। किमर्थं? ग्राहकत्वं नाम शब्दे एव भवति। केवलं भवतां कर्णपुटे शब्दः आयाति इति कृत्वा तस्य अर्थबोधः भवेत् इति नास्ति। तत्र बुद्धौ सः अर्थः अपेक्षितः अस्ति। तत्र तस्य कारणं किमस्ति इत्युक्ते, यदा वयं घ्राणेन्द्रियेण सुगन्धस्य अनुभवं कुर्मः, घ्राणेन्द्रियेण किं कुर्मः? सुगन्धस्य अनुभवं कुर्मः। परन्तु घ्राणेन्द्रिये सुगन्धः अस्ति वा? एषः एकः महत्त्वपूर्णविषयः। भवन्तः सुगन्धस्य अनुभवं कुर्वन्ति केन इन्द्रियेण? नासिकया, घ्राणेन्द्रियेण। तर्हि घ्राणेन्द्रियस्य सुगन्धः अस्ति वा? सुगन्धस्य ग्रहणं कुत्र भवति? सुगन्धस्य ग्रहणं नासिकायां न भवति, सुगन्धस्य ग्रहणं बुद्धौ भवति। नासिकया गृह्णाति, परन्तु नासिकायाः गन्धः नास्ति। यदा भवन्तः दुर्गन्धः वा सुगन्धः वा किमपि भवतु, नासिकायाः नास्ति, नासिका तद् गृह्णाति, तावदेव। एवं श्रवणेन्द्रियस्यापि अर्थबोधः श्रवणेन्द्रियस्य न भवति। अर्थग्रहणं नाम बुद्धौ भवति, श्रवणेन्द्रियस्य कार्यं नास्ति। श्रवणेन्द्रियः ग्राहकः न भवति। ग्राहकः ग्राह्यम् उभयं शब्दमेव भवति, इन्द्रियस्य रोल् नास्ति तत्र इति वदति। यदा घ्राणेन्द्रियस्य इव तेन कारणेन यदा इन्द्रियाणि शब्दस्य इव स्वरूपप्रकाशकाः न भवन्ति, इत्युक्ते ग्राह्याः न भवन्ति, ग्राह्यानि न भवन्ति, इन्द्रियाणि ग्राह्यानि न भवन्ति इति अर्थः। सो अस्माकं विषयः स्पष्टः। शब्द अर्थयोः सम्बन्धं, तस्य ग्रहणं यस्य पूर्वमेव अस्ति, स एव शब्दश्रवणेन अर्थम् अवगन्तुं शक्नोति। अतः अनिर्ज्ञातरूपत्वात् यदि शब्दस्य अर्थेन सह यः निर्धारितं रूपम् अस्ति, निर्धारितः सम्बन्धः अस्ति, तद् यदि नास्ति चेत्, अर्थात् तद् अनिर्धारितम् अस्ति चेत्, अनिर्ज्ञातम् इत्युक्ते अनिर्धारितम् इति अर्थः, तर्हि सः शब्दः तस्य अर्थविषये तद् वयम् अस्माकं मनसि बुद्धौ अनिर्ज्ञातरूपत्वम् अस्ति चेत् किं भवति? किमाह इति अभिधीयते। अरे आपने क्या बोला, भवान् किम् उक्तवान् इति प्रश्नं पृच्छति। पुनः द्वितीयः भागः अस्ति, तत्र भागे उक्तं प्रकाश्ये अर्थे शब्देन, प्रकाश्ये अर्थे शब्देन अर्थः प्रकाश्यते। तर्हि प्रकाश्ये अर्थे अर्थात् बोधनीये अर्थे अथवा बोधनीयेषु अर्थेषु तथा इन्द्रियाणां स्वरूपं न गृह्यते। तत्र इन्द्रियाणां ग्राह्यत्वं तत्र नास्ति इत्यर्थः। केवलं भवतः श्रवणेन्द्रियमस्ति, अरे तर्हि बहु सुन्दरमासीत्, विश्वस्य कामपि भाषां कोऽपि वा भवतु, श्रवणेन्द्रियमस्ति खलु अस्माकं, तेन श्रुत्वा वयम् अवगन्तुं शक्नुमः। तथा तु न भवति। वयं यां भाषां जानीमः, यस्याः भाषायाः पदपदार्थयोः सम्बन्धः अस्ति, तामेव भाषां वयम् अवगन्तुं शक्नुमः। इन्द्रियाणां सामर्थ्यं नास्ति, इन्द्रियाणि केवलं करणानि, तत्र किमपि रोल् नास्ति तस्य। प्रकाशे अर्थे इन्द्रियाणां स्वरूपं न गृह्यते इति स्पष्टं। तत्र इन्द्रियाणां स्वरूपस्य ग्रहणं न भवति, तत्र ग्राह्यत्वं नास्ति इति स्पष्टं। सो अहं पश्यामि एतावदेव एतस्य विवरणमस्ति। तेन वारम् एवमेव मनसः अपि विषयः अस्ति।
यदा भवन्तः केवलं श्रवणेन यदा वर्गे उपविशामः मध्ये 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 उपविश्य वर्गेषु छात्राः दिवास्वप्नं पश्यन्ति व्याकरणं शिक्षकः बहु वदति छात्रं पृच्छति भवान् किमपि अवगतवान् वा चाहे भवान् किम् उक्तवान् इति पृच्छति कारणं किमपि न श्रुतवान् सः केवलं श्रवणेन्द्रियस्य कार्यं चलति तद् बुद्धौ गत्वा न प्रतिफलति बुद्धौ गत्वा तत्र बोधं न जनयति तेन कारणेन सः किमाह इति पृच्छति किम् उक्तवान् भवान् किं पृष्टवान् भवान् इति पृच्छति तर्हि शब्दार्थग्रहणं शब्दस्य ग्रहणं भवति तत्र पठं श्रवणेन्द्रियेण केवलं शब्दस्य ग्रहणं भवति तत्र बुद्धौ अर्थस्य बोधः भवति श्रवणेन्द्रियेण अर्थबोधः न भवति इति स्पष्टम् अतः अनिर्ज्ञातरूपत्वात् शब्दे श्रुते अपि किम् आह इति अभिधीयते प्रकाश्ये अर्थे तथा इन्द्रियाणां स्वरूपं न गृह्यते इति तस्य अन्वयः एतावदेव अत्र वक्तव्यमस्ति एकनिमिषद्वयं तत्र कोऽपि बहिरागतः अस्ति एकनिमेषः एकक्षणम् इदानीं किञ्चित् कश्चन दीर्घः विषयः आरभते इतः इदानीं 57 अस्ति कारिका 59 तः 59 आरभ्य 57 अभवत् 58 आरभ्य कियत् पर्यन्तं 69 पर्यन्तं तत्र स्वं रूपं शब्दस्य अशब्दसंज्ञा इति वयं जानीमः पाणिनीयं सूत्रं तस्य आधारेण शब्दार्थयोः विषये पुनः प्रतिपादनं भवति स्वं रूपम् इत्यस्य व्याख्या भवति तत्र जाति व्यक्तिभेदः इत्यादि भवति तत्र स्वं रूपम् इत्यस्य व्याख्या भवति तत्र 58 तः 69 पर्यन्तं वयं जानीमः व्याकरणशास्त्रे स्वं रूपं शब्दस्य असब्जसंज्ञा इति सूत्रं वयं जानीमः स्वं रूपं शब्दस्य अशब्दसंज्ञा इति शब्दस्य स्वं रूपं संज्ञि शब्दशास्त्रे या संज्ञा तां विना इति सूत्रार्थः व्याकरणशास्त्रे एवमस्ति पश्यतु संज्ञा अनन्तरं संज्ञी इति भागद्वयम् देवदत्तः इति कस्यचित् संज्ञा देवदत्तः इति मनुष्यः तस्य संज्ञी इति संज्ञा संज्ञी सम्बन्धः संज्ञा इति तस्य अवबोधनात्मकः यः शब्दः सा संज्ञा अनन्तरं तत् पदार्थः संज्ञी इति अस्ति शब्दः सामान्यतः संज्ञा तस्य अर्थः संज्ञी भवति यदा वयं वदामः किमपि स्वीकृत्य एषा कुञ्चिका इति अहम् उक्तवान् कुञ्चिका इत्युक्ते कुञ्चिका इति संज्ञा अस्ति तेन सह मम हस्ते यः वस्तुविशेषः अस्ति सः संज्ञी अस्ति इति संज्ञा अनन्तरं संज्ञी इति सम्बन्धः व्याकरणशास्त्रे एतद् भिन्नं भवति खलु संज्ञा इति भिन्नः एकः शब्दः संज्ञा इति अर्थः पदार्थः परन्तु अयं नियमः व्याकरणशास्त्रे सर्वत्र न भवति व्याकरणशास्त्रे शब्दः एव संज्ञा अपि भवति शब्दः एव संज्ञी अपि भवति कथमिति वदामि भवन्तः पश्यन्तु अग्नेर्ढक् इति सूत्रम् अग्नेः ठक् इति आग्नेय शब्दः
यत्र आग्नेयशब्दे तत्र किं भवति? आग्नेयशब्दस्य विषयः यत्र आगच्छति तत्र किं तत्र ढक् प्रत्ययः भवति इति उक्तं। तत्र ढक् प्रत्ययः कस्मात् भवति इति उक्तं पृष्टम् अस्माभिः। तर्हि अग्नि इति सूत्रे शब्दः आगतः। तर्हि तत्र अग्निशब्दस्य संज्ञा किं भवेत्? ढक् प्रत्ययः अग्नेः इति उक्तं। तर्हि ढक् प्रत्ययः कुतः भवति? अग्निशब्दात् भवति। तर्हि तत्र अग्नि इति संज्ञापि अग्नि अस्ति। अनन्तरं तस्य संज्ञा कस्मात् ढक् प्रत्ययः भवति? साक्षात् अग्नेः न भवति, साक्षात् पदार्थः न भवति। तत्र तत्र शब्दः एव संज्ञा, शब्दः एव संज्ञा च, उभयमपि एकमस्ति। शब्दः संज्ञा च भवति, संज्ञा च भवति। कारणं ढक् प्रत्ययः भवन्तः कुतः कुर्वन्ति? ढक् प्रत्ययः संज्ञाः करोति खलु, संज्ञातः न भवति। संज्ञा तु बोधनमात्रमस्ति, संज्ञा संज्ञिनं बोधयति। तर्हि संज्ञा का अस्ति? संज्ञा ओरिजिनल पदार्थः अग्निः भवति वा? न भवति। शब्दः एव तत्र संज्ञा भवति। यथा स्त्रीभ्यो ढक् इति सूत्रम्। तर्हि स्त्रीभ्यो ढक् इत्युक्ते स्त्री इति संज्ञा, स्त्री इति शब्दः संज्ञा, स्त्री संज्ञा नहीं है, नास्ति। स्त्री इति संज्ञा, स्त्री इति शब्दः संज्ञा इति भवति सामान्य विषये। सामान्य विषये तथा भवति। तदेव शब्दस्य स्वं रूपम् इति उक्तम्। शब्दस्य स्वं रूपम्, शब्दस्य स्वं रूपं संज्ञा। तत्र संज्ञा संज्ञा समानमेव अस्ति। शब्दः एव संज्ञा, व्याकरणशास्त्रे शब्दः एव संज्ञा। सर्वत्र तथा नास्ति। यदा व्याकरणशास्त्रे संज्ञाः भवन्ति, यदा वृद्धि, गुणः, टी, घु इत्यादि संज्ञाः भवन्ति, तत्र शब्दग्रहणं नास्ति। तत्र शब्दः संज्ञा भवति। यदा वृद्धि इति, वृद्धिः इत्युक्ते तत्र वृद्धिः भवति, तत्र वृद्धिः स्यात् इत्युक्ते वृद्धिः इति शब्दः न स्यात्। वृद्धेः तत्र संज्ञा अस्ति आदैच्। व्याकरणशास्त्रे संज्ञा इत्युक्ते व्याकरणशास्त्रस्य संज्ञा वृद्धि संज्ञा। वृद्धि इति संज्ञा, तस्य संज्ञा किमस्ति? आदैच्। संज्ञा वृद्धि, तस्य संज्ञा आदैच्। तर्हि व्याकरणशास्त्रस्य याः पारिभाषिकसंज्ञाः भवन्ति तत्र तस्य अर्थस्य ग्रहणं कर्तव्यम् इति अस्ति। वृद्धिः स्यात् इत्युक्ते वृद्धि इति शब्दस्य ग्रहणं भवति, वृद्धि इत्यर्थे आदैच् इत्यस्य ग्रहणं भवति इत्यर्थः। तदेव तत्र सूत्रस्य द्वितीयभागे प्रतिपादयति। या संज्ञा तां विना, या संज्ञा तां विना। या संज्ञा माने इत्युक्ते व्याकरणशास्त्रे या संज्ञा अस्ति तां संज्ञां विहाय अन्यत्र सर्वत्र शब्दस्य स्वरूपं, शब्दस्य स्वं रूपं व्याकरणशास्त्रे वयं पारिभाषिकसंज्ञाः सन्ति, तेषां विषये भिन्नः। तत्र तु संज्ञा अनन्तरसंज्ञा इति तस्य अर्थः गृह्यते। यदा वृद्धि इत्युक्ते आदैच् गृह्यते। परन्तु अग्नि इत्युक्ते अग्निरेव गृह्यते, अग्निपदार्थस्य ग्रहणं न भवति। वयं शीघ्रं महानसं प्रति न धावामः। वैयाकरणः अग्नेः ठक् इति आचार्येण उक्तं, तर्हि इदानीं साक्षात् अग्निपर्यन्तं गत्वा तत्र ठक् प्रत्ययं योजयामः इति कोऽपि न चिन्तयति। वयं तत्र ठक् प्रत्ययं तु अग्निशब्दादेव तत्र योजयामः। तर्हि तत्र शब्दः एव संज्ञा, शब्दः एव संज्ञा इति जातम्। तस्मिन् विषये इदानीम् अग्रे प्रतिपादनं भवति। तद् वस्तुतः एका कल्पना अस्ति। तत् किमस्ति? उपाधिभेदः इति उच्यते तद्। यदा उदाहरणाय एकं लौकिकम् उदाहरणम् अहं वदामि। सुवर्णम् अङ्गुलीयकम् अस्ति। सुवर्णम् अङ्गुलीयकम्, सुवर्णम् अङ्गुलीयकम् इत्युक्ते तत्रापि एवम् आरोपितभेदः।
कुत्र सुवर्णमस्ति इति पृच्छति चेत् भवन्तः किं दर्शयन्ति? अङ्गुलीयकं दर्शयन्ति। सत्यं? सुवर्णं कुत्र इति अङ्गुलीयकं दर्शयति। तर्हि अङ्गुलीयकं कुत्र इति सुवर्णं दर्शयति। तर्हि सुवर्ण अङ्गुलीययोः कः भेदः? सुवर्णः कुत्र अस्ति इति अङ्गुलीयकं दर्शयति। अनन्तरम् अङ्गुलीयकं कुत्र अस्ति चेत् तदेव दर्शयति। उभयत्रापि भवन्तः अङ्गुलीयकमेव दर्शयन्ति। भवतां हस्ते एकमेव अस्ति अङ्गुलीयकं, तत् सुवर्णमपि अस्ति अङ्गुलीयकमपि अस्ति। एवमेव अत्र शब्दः किं भवति? शब्दः संज्ञापि भवति, संज्ञी अपि भवति। संज्ञापि भवति, संज्ञी अपि भवति इति तत्र एक एव शब्दः, यदा अग्निशब्दः उदाहरणाय, स एव शब्दः संज्ञारूपेण, स एव शब्दः संज्ञिरूपेण च विरोधेन विना तिष्ठति। तत्र कोऽपि विरोधः नास्ति। न एवं नास्ति, तत्र विरोधः अस्ति। भवन्तः अग्नि इति शब्दः उक्तः, वयं तस्य अर्थे एव ठक् प्रत्ययं कुर्मः इति अस्माकं शाढ्यं नास्ति। तथा तु नास्ति। आचार्यः तथा शाढ्यं मा भवतु इति कृत्वा स्वं रूपं शब्दस्य अशब्दसंज्ञा इति सूत्रं पूर्वमेव उक्तवान्। तर्हि तं विषयम् अधिकृत्य इदानीम् अग्रिमा कारिका, इतः आरभ्य अग्रे एषः विषयः अग्रे अनुवर्तेत। तर्हि वयम् इदानीम् एतां कारिकां पश्यामः। भेदेनावगृहीतौ द्वौ शब्दधर्मावपोद्धृतौ भेदकार्येषु हेतुत्वं अविरोधेन गच्छतः। पुनरेकवारं। भेदेनावगृहीतौ द्वौ शब्दधर्मावपोद्धृतौ भेदकार्येषु हेतुत्वं अविरोधेन गच्छतः। तर्हि ग्राह्यत्वं ग्राहकत्वम् इति उभयम् इति स्वरूपद्वयं शब्दानाम् उक्तं। तद्वयं परस्परविरुद्धं नास्ति। संज्ञा संज्ञी इव तौ द्रष्टव्यौ इति अस्माकं विषयः। भेदेन अवगृहीतौ द्वौ शब्दधर्मौ अपोद्धृतौ भेदकार्येषु हेतुत्वम् अविरोधेन गच्छतः इति पदच्छेदः। भेदेन अवगृहीतौ द्वौ शब्दधर्मौ अपोद्धृतौ भेदकार्येषु हेतुत्वम् अविरोधेन गच्छतः इति तत्र पदच्छेदः। द्वौ शब्दधर्मौ इति आरम्भः। द्वौ शब्दधर्मौ। किं शब्दधर्मौ द्वौ? ग्राह्यत्वं ग्राहकत्वं। द्वौ शब्दधर्मौ इत्युक्ते ग्राह्यत्वं ग्राहकत्वम् इति द्वौ शब्दधर्मौ। ग्राह्यत्वं